ओम श्री गुरुभ्यो नमः। अष्टाध्यायी सूत्रपाठे द्वितीयोऽध्यायः। अनभिहिते कर्मणि द्वितीया तृतीया च होश्छन्दसि अन्तरान्तरेण युक्ते कालाध्वनोरत्यन्तसंयोगे अपवर्गे तृतीया सप्तमी पंचम्योकारकमध्ये कर्मप्रवचनीययुक्ते द्वितीया यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी पंचम्यपां परिभिः प्रतिनिधिप्रतिदाने च यस्माद् गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायामनध्वनि चतुर्थी संप्रदाने क्रियार्थोपपदस्य च कर्मणि स्थानिनः तुमर्था च भाववचनात् नमस्वस्ति स्वाहा स्वधारं वषड्योगाच्च मन्यकर्मण्यनादरे विभाषा प्राणिषु कर्तृकरणयोस्तृतीया सहयुक्ते प्रधाने येनाङ्गविकारः इत्थं भूतलक्षणे संज्ञोऽन्यतरस्यां कर्मणि हेतौ अकर्तरयिर्णे पंचमी विभाषागुणे स्त्रियां षष्ठी हेतुप्रयोगे सर्वनाम्नस्तृतीया च अपादाने पंचमी अन्यारादितरत्ते दिक्शब्दांचूत्तरपदाजाहि युक्ते षष्ठ्यदसर्थ प्रत्ययेन एनपा द्वितीया पृथग्विना नानाभिस्तृतीयान्यतरस्यां करणे च स्तोकाल्पकृच्छ्र कतिपयस्या सत्त्ववचनस्य दूरान्तिकार्थैः षष्ठ्यन्यतरस्यां दूरान्तिकार्थेभ्यो द्वितीया च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणं षष्ठी चानादरे स्वामीश्वराधिपतिपदायाद साक्षिप्रतिभूप्रसूतैश्च आयुक्तकुशलाभ्यां च सेवायां यदश्च निर्धारणं पंचमी विभक्ते साधुनिपुणाभ्यामर्चायां सप्तम्यप्रदेः प्रसिद्धोत्सुकाभ्यां तृतीया च नक्षत्रे च लुपि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा संबोधने च सामन्त्रितम् एकवचनं सम्बुद्धिः षष्ठी शेषे ञो विदर्थस्य करणे अधिकर्तदयेषां कर्मणि क्रियः प्रतियत्ने रुजार्थानां भाववचनानामज्वरेः आशिषिनाथः जासिनिप्रहणनाटक्राध पिशां हिंसायां व्यवहृपणोः समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे द्वितीया ब्राह्मणे प्रेष्य ब्रुवोर्हविषो देवता संप्रदाने चतुर्थ्यर्थे बहुलं छन्दसि यजेश्च करणे कृत्वोऽर्थप्रयोगे कालेऽधिकरणे कर्तृकर्मणोः कृते उभयप्राप्तो कर्मणि तस्य च वर्तमाने अधिकरणवाचिनश्च न लोकाव्ययनिष्ठा खलर्थतृणाम् अकेनोर्भविष्यदाधमन्ययोः कृत्यानां कर्तरिवां तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां चतुर्थी चाशिष्यायुष्यमद्रभद्र कुशलसुखार्थहितैः अनभिहित इत्थं भूतयतश्च प्रेष्य ब्रुवोस्त्रयोदशाम् इति द्वितीयाध्याये तृतीयः पादः। ओम।